गुरुर्ब्रह्मा। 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 गुरुर्विष्णुः। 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 गुरुर्देवो। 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 महेश्वरः। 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 गुरुः साक्षात्। गुरुः साक्षात्। गुरुः साक्षात्। परब्रह्म। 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 तस्मै। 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 श्रीगुरवे। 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 नमः। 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 Here you have to note that in the second line, Parabrahma is ending in a hraswa. Full line. Gurur Brahma, Gurur Vishnuhu, Gurur Devo Maheshwaraha. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। Full shloka. Gurur Brahma, full line in raga. Gurur Brahma गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। Full shloka. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः।